ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో శ్రీ తులసీ కవచం. ఓం శ్రీ మాత్రే నమః. ఓం అస్య శ్రీ తులసీ కవచ స్తోత్ర మహామంత్రస్య శ్రీ మహాదేవ ఋషిః అనుష్ఠుప్ ఛందః శ్రీ తులసీ దేవత మనో ఈప్సిత కామనా సిద్ధ్యర్థే జపే వినియోగః. तुलसी श्री महादेवी नमः पंकजधारिणी शिरो मे तुलसी पातु फालं पातु यशस्विनी दृशौ मे पद्मनयना श्री सखी श्रवणे मम घ्राणं पातु सुगन्धा मे मुखं च सुमुखी मम जिह्वा मे पातु शुभदा कण्ठं विद्यामयी मम स्कन्धौ कल्हारिणी पातु हृदयं विष्णुवल्लभे पुण्यदा मे पातु मध्यं नाभिं सौभाग्यदायिनी कटिं कुण्डलिनी पातु ऊरू नारदवन्दिता जननी जानुनी पातु जङ्घे सकलवन्दिता नारायणप्रिये पादौ सर्वाङ्गं सर्वरक्षिणी संकटे विषमे दुर्गे भये वादे महाहवे नित्यं हि सन्ध्ययो पातु तुलसी सर्वतः सदा इतीदं परमं गुह्यं तुलस्याः कवचामृतं मर्त्यानाम् अमृतार्थाय भीतानाम् अभयाय च मोक्षाय च मुमुक्षूणां ध्यायिनां ध्यानयोगकृत् वश्याय वश्यकामानां विद्यायै वेदवादिनां द्रविणाय दरिद्राणां पापिनां पापशान्तये अन्याय कुलितानां च स्वर्गाय स्वर्गमिच्छतां वैश्यव्यं पशुकामानां पुत्रदं पुत्रकाङ्क्षिणां राज्याय भ्रष्टराजानाम् अशान्तानां च शान्तये भक्त्यर्थं विष्णुभक्तानां विष्णुः सर्वान्तरात्मनः जाप्यं त्रिवर्गसिद्ध्यर्थं गृहस्थेन विशेषतः उद्यन्तं चण्डकिरणम् उपास्ताय कृताञ्जलिः तुलसीकानने तिष्ठन् आसीनो वा जपेदिदम् सर्वान् कामान् वाप्नोति तथैव मम सन्निधिं मम प्रियकरं नित्यं हरिभक्तिविवर्धनं यस्मान्यनुपजानाति तस्या अङ्गं प्रमार्जयेत् सा पुत्रं लभते दीर्घाजीविनं चाप्यरोगिणं वन्ध्यायामार्जयेदङ्गं कुशैर्मन्त्रेण साधकः सापि संवत्सरादेव गर्भं दत्ते मनोहरम् अश्वत्थे राजवस्याधिजपेदग्रे स्वरूपभाक् फलाशमूले विद्याधि तेजोर्जभिमुखो भवेत् कन्याधि चण्डिका गेहे शत्रुहत्यैर्गृहे मम श्रीकामो विष्णुगेहे च उद्याने स्त्रीवशा भवेत् किमत्र बहुनोक्तेन शृणु सैन्येश तत्त्वतः यं यं काममभिध्यायेत् तं तं प्राप्नोत्य संशयम् मम गेहे गतस्त्वं तु तारकस्य वधेच्छया जपन् स्तोत्रं च कवचं तुलसीगतमानवः मण्डले तारकं हर्ता भविष्यसि न संशयः इति श्रीब्रह्माण्डपुराणे तुलसी महात्म्ये तुलसी कवचम संपूर्णम्. ओम श्री मात्रे नमः. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ లైక్, షేర్, కామెంట్. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.